प्रातः सन्द्रस्तभोजक्षितिपतिवचसा प्रस्तुते मल्लतूर्ये संगे राज्ञां च मञ्चान् अभिययुषि संगे राज्ञां च मञ्चानभिययुषि गदे नन्दगोपे अभिहर्म्यं नन्दगोपे विहर्म्यं कंसे सौधा अधिरूढे त्वम् अभि सौधाधिरूढे त्वमभि सहबलः सहबल स अनुगः चारुवेषः सानुगश्चारुवेषो रङ्गद्वारं गतः अभूः गतोऽभू कुपितकुवलया पीडनागावलीडं पीडनाग आवलीडं पीडनागावलीडं प्रातःसन्द्रस्तभोजक्षितिपतिवचसा प्रस्तुते मल्लतूर्ये संगे राज्ञां च मञ्चानभिययुषि गदे नन्दगोपे विहर्म्यं कंसे सौधाधिरूढे त्वमभि सहबल सानुगश्चारुवेषो रङ्गद्वारं गतोऽभू कुपितकुवलया पीडनागावलीडम् पापिष्टा अपेहि मार्गाद् द्रुतमिति वचसा निष्ठुरक्रुद्धबुद्धेः अम्बष्टस्य प्रणोदाद् अधिकजवजुषा हस्तिना गृह्यमाणः निष्ठुरक्रुद्धबुद्धेरम्बष्टस्य प्रणोदादधिकजवजुषा हस्तिना गृह्यमाणः केलीमुक्तः अद केलीमुक्तोद गोपीकुजकलशचिरस्पर्धिनं कुम्भमस्य व्याहत्य अलीयदाः त्वं व्याहत्यालीयदास्त्वं चरणभुवि पुनः निर्गतः वल्गुहासि पुनर्निर्गतो वल्गुहासि पापिष्टापेहि मार्गाद् द्रुतमिति वचसा निष्ठुर क्रुद्धबुद्धेरम्बष्टस्य प्रणोदात् अधिकजवजुषा हस्तिना गृह्यमाणा केलीमुक्तोदगोपीकुजकलशचिरस्पर्धिनं कुम्भमस्य व्याहत्यालीयदास्त्वं चरणभुवि पुनर्निर्गतो वल्गुहासि हस्तप्राप्यः अभि अगम्यः स्लडिति मुनिजनस्य इव धावन् गजेन्द्रं हस्तप्राप्योऽप्यगम्यो स्लडिति मुनिजनस्येव धावन् गजेन्द्रं क्रीडन् क्रीडन्नापात्य भूमौ पुनः अभिपततः तस्य दन्तं सजीवं क्रीडन्नापात्य भूमौ पुनरभिपततस्तस्य दन्तं सजीवं मूलाद् उन्मूल्य तन्मूलक महिद महामौक्तिकानि आत्ममित्रे मूलादुन्मूल्य तन्मूलक महिद महामौक्तिकान्यात्ममित्रे प्रादाः त्वं हारम् एभिः ललित विरजितं राधिकायै दिश इति
प्रादास्त्वं हारमेभिर्ललितविरजितं राधिकायै दिशेदि हस्तप्राप्योऽप्यगम्यो स्लडिति मुनिजनस्येव धावन् गजेन्द्रम् क्रीडन्नापात्य भूमौ पुनरपि पततस्तस्य दन्तं सजीवम् मूलादुन्मूल्य तन्मूलगमहितमहामौक्तिकान्यात्ममित्रे प्रादास्त्वं हारमेभिर्ललितविरजितं राधिकायै दिशेदि गृह्णानं दन्तम् अंसे युधम् अध हलिना रङ्गम् अङ्ग आविशन्तं गृह्णानं दन्तमंसे युधमदहलिना रङ्गमङ्गाविशन्तं त्वां मङ्गल्य अङ्ग भङ्गि रभस हृदमनोलोचना वीक्ष्य लोकाः त्वां मङ्गल्यङ्ग भङ्गीरभस हृदमनोलोचना वीक्ष्य लोका हं हो धन्यः हि नन्दः नहि पशुपाल अङ्कना नो यशोदा हम हो धन्यो हि नन्दो नहि पशुपालाङ्गनानो यशोदा नो धन्य ईक्षणाः धन्येक्षणाः स्म स्मस्त्रिजगति वयम् एव इति सर्वे शशंसुः नो धन्येक्षणा स्म स्त्रिजगति वयम् एव इति सर्वे शशंसुः गृह्णानं दन्तमंसे युधमदहलिना रङ्गमङ्गाविशन्तं त्वामङ्गल्यङ्गभङ्गीरभसहृदमनोलोचना वीक्ष्य लोका हं हो धन्यो हि नन्दो नहि पशुपालाङ्गना नो यशोदा नो धन्येक्षणा स्म स्त्रिजगति वयमेवेदि सर्वे शशंसो पूर्णं ब्रह्मैव साक्षात् निरवधि परम आनन्दसान्द्रप्रकाशं पूर्णं ब्रह्मैव साक्षात् निरवधि परमानन्दसान्द्रप्रकाशं गोपेषु त्वं व्यलासीः न गलु बहुजनैः तावद् आवेदितः अभूः गोपेषु त्वं व्यलासीर्न खलु बहुजनैस्तावदावेदितो भू दृष्ट्वाद त्वां तदा इदं दृष्ट्वाद त्वां तदेदं प्रथममुपगदे पुण्यकाले जनौगाः दृष्ट्वाद त्वां तदेदं प्रथममुपगदे पुण्यकाले जनौगा पूर्णानन्दा विपापा सरसम् अभिजगुः त्वद् कृतानि स्मृतानि पूर्णानन्दा विपापा सरसमभिजगुस्तुत्कृतानि स्मृतानि पूर्णं ब्रह्मैव साक्षात् निरवधि परमानन्दसान्द्रप्रकाशं गोपेषु त्वं व्यलासीर्न खलु बहुजनैस्तावदावेदितो भू दृष्ट्वाद त्वां तदेदं प्रथममुपगदे पुण्यकाले जनौगा पूर्णानन्दा विपापा सरसमभिजगुस्तुत्कृतानि स्मृतानि
चाणूरः मल्लवीरः तदनु नृपगिरा मुष्टिकः मुष्टिशाली त्वां रामं च अभिपेदे स्लडिति मिदो मुष्टिपाद अधिरूक्षम् चाणूरो मल्लवीरस्तदनु नृपगिरा मुष्टिको मुष्टिशाली त्वां रामं चाभिभेदे स्लडिति मिदो मुष्टिपादाधिरूक्षम् उल्पाद आपादन आकर्षण विविध रणानि आसदां तत्र चित्रं मृत्योः प्राक् एव मल्ल प्रभुः अगमद् अयं भूरिशः बन्धमोक्षान् उल्पादापादनाकर्षण विविध रणान्यासदां तत्र चित्रं मृत्यो प्रागेव मल्ल प्रभुरगमदयं भूरिशो बन्धमोक्षान् चाणूरो मल्लवीरस्तदनु नृपगिरा मुष्टिको मुष्टिशाली त्वां रामं चाभिभेदे स्लडिति मिदो मुष्टिपादाधिरूक्षम् उल्पादापादनाकर्षण विविधरणान्यासदां तत्र चित्रम् मृत्यो प्रागेव मल्ल प्रभुरगमदयं भूरिशो बन्धमोक्षान् हा दिक् कष्टं कुमारौ सुललितवपुषौ मल्लवीरौ खडोरौ न द्रक्ष्यामः व्रजामः त्वरितम् इति जने भाषमाणे तदानीं हा दिक् कष्टं कुमारौ सुललितवपुषौ मल्लवीरौ खडोरौ न द्रक्ष्यामो व्रजामस्त्वरितमिति जने भाषमाणे तदानीं चाणूरं तं कर उद्भ्रामण विगलद् असुं कर उद्भ्रामण विगलद् असुं पोदय आसिद उर्व्यां पोदयामासिदोर्व्यां पिष्टः अभून्मुष्टि कः अभि द्रुतम् अद हलिना नष्टशिष्टैः ददावे चाणूरं तं करोद्भ्रामणविगलदसुं पोदयामासिदोर्व्यां पिष्टोभून्मुष्टिकोऽपि द्रुतमदहलिना नष्टशिष्टैर्ददावे हादे कष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कडोरौ न द्रक्ष्यामो व्रजामस्त्वरितमिति जने भाषमाणे तदानीं चाणूरं तं करोद्भ्रामणविगलदसुं पोदयामासिदोर्व्यां पिष्टो भून्मुष्टिकोऽपि द्रुतमदहलिना नष्टशिष्टैर्ददावे कंसः संवार्य तूर्यं गलमदिः अविदन् कार्यम् आर्यान् पितॄन् तान् आहन्तुं व्याप्तमूर्तेः तव च समशिषद दूरम् उत्सारणाय कंसः संवार्य तूर्यं गलमदिरविदन् कार्यमार्यान् पितॄंस्तान् आहन्तुं व्याप्तमूर्ते स्तव च समशिष दूरमुत्सारणाय रुष्टः दुष्टे उक्तिभिः दुष्टोक्तिभिः त्वं गरुड इव गिरिं मञ्जम् अञ्जन् उदञ्जद मञ्जमञ्जन्नुदञ्जद गड्ग
व्यावल्ग दुस्संग्रहम् अपि च हडाद् प्राग्रहीः औग्रसेनीं प्राग्रहीरौग्रसेनीं रुष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्जमञ्जन्नुदञ्जत् गड्गव्यावल्गदुस्सङ्ग्रहमभिज हडाद् प्राग्रहीरौग्रसेनीम् कंससंवार्यतोर्यं गलमधिरविदन् कार्यमार्यान् पितॄंस्तानाहन्दो व्याप्तमूर्तेस्तवज समशिष दूरमुल्सारणाय रुष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरे मञ्जमञ्जन्नुदञ्ज गड्गव्यावल्गदुस्सङ्ग्रहमभिजहडात् प्राग्रहीरौग्रसेनीम् सद्यः निष्पिष्टसन्धिं भुवि नरपतिम् आपात्य तस्य उपरिष्टात् सद्यो निष्पिष्टसन्धिं भुवि नरपतिमापात्य तस्योपरिष्टात् त्वयि आपात्ये त्वय्यापात्ये तदा एव तदैव त्वदुपरि पतिता नाकिनां पुष्पवृष्टिः किं किं ब्रूमः तदानीं सततमपि भिया त्वद्गदात्मा सह बेजे सायुज्यं त्वद्वदोक्ता परमियं वासना कालनेमेः सद्यो निष्पिष्टसन्धिं भुवि नरपतिमापात्य तस्योपरिष्टात् त्वय्यापात्ये तदैव त्वदुपरि पतिता नाकिनां पुष्पवृष्टि किं किं ब्रूमस्तदानीं सततमभिभिया त्वद्गदात्मा सबेजे सायुज्यं त्वद्वदोक्ता परमियं वासना कालनेमे तद् भ्रात्यून् अष्टपिष्ट्वा द्रुतम् अद पितरौ सन्नमन् उग्रसेनम् तद्भ्रात्यून् अष्टपिष्ट्वा द्रुतमद पितरौ सन्नमन्नुग्रसेनं कृत्वा राजानम् उच्चैः यदुकुलम् अखिलं मोदयन् कामदानैः कृत्वा राजानमुच्चैर्यदुकुलमखिलं मोदयन् कामदानै भक्तानाम् उत्तमं च उद्धवम् अमरगुरो आप्तनीतिं सगायम् भक्तानामुत्तमं चोद्धवममरगुरोराप्तनीतिं सगायम् लब्ध्वा तुष्टः नगर्यां पवनपुरपदे रुन्दिमे सर्वरोगान् लब्ध्वा तुष्टो नगर्यां पवनपुरपदे रुन्दिमे सर्वरोगान् तद्भ्रात्यूनष्टपिष्ट्वा द्रुतमदपितरौ सन्नमन्नुग्रसेनं कृत्वा राजानमुच्चैर्यदुकुलमखिलं मोदयन् कामदानै भक्तानामुत्तमं चोद्धवममरगुरोराप्तनीतिं सगायं लब्ध्वा तुष्टो नगर्या पवनपुरपदे रुन्दिमे सर्वरोगान्